श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। न सर्वेभ्यः श्रोतृभ्यः अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते इयङ्लुक् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् ज्वरत्वरस्रिव्यमिमामुपधायाश्च इति सूत्रे किं किम् अनुवर्तते किं किं नानुवर्तते इति मूले एव ये विचाराः उक्ताः तान् विचारानादाय अस्माभिः विमर्शः कृतः। तत्र उक्तम् अनुनासिकग्रहणं च अनुवर्तते इति। अवतेः मन् प्रत्यये तस्य टिलोपे ओम् इति दर्शनात् इति तत्र उक्तम्। नाम ओम् इत्यादिकस्य प्रयोगस्य साधनाय तत्र प्रकृते अनुनासिकग्रहणम् अनुवर्तनीयम्। अन्यथा तत्र अवतेः मनि तत्र मन् यः प्रत्ययः वर्तते स म इति अवशिष्यते, सः झलादिः अपि न भवति, क्विस्तु नास्ति एव, नाम क्विरूपः तु नास्ति एव इति। ततः मोमोति मामवीति मोमूतः मामवति मामोषि मामोमि मामावः मामूमः मामोतु मामूतात् मामूहि मामवानि अमामोत् अमामोह अमामवम् अमामाव अमामुम इत्यादीनि मूले प्रदत्तानि रूपाणि पुरस्कृत्य सर्वेषु अपि लकारेषु अस्माभिः अत्र रूपाणि उक्तानि दृष्टानि। ततः ज्वरतुर इत्यादि सूत्रे ज्वरादीन् धातून् आदायापि तत्र रूपाणि सम्भवन्ति इति व्याख्यायां जाज्वरीति जाजूर्ति तात्वरीति तातूर्ति सेस्रवीति सेस्रोति इत्यादीनि उदाहरणानि दृष्टानि। तत्र अवतेस्तु यणभावात् क्विपि उदाहरणं भवति इति तत्र उक्तम्। उदाहरणं प्रदर्शितमपि ऊः उवौ उवः इत्यादीनि उदाहरणानि भवन्ति इति। ततः राल्लोपः इति सूत्रं न धातुरपार्थधातुके इति सूत्रं च बोधयितुकामेन ग्रन्थकारेण त्रुवि इति धातुः हिंसार्थकः अत्र यङ्लुकि स्वीकृतः। तस्य तोतूर्वीति इति रूपं लटः प्रथमपुरुषस्य एकवचने ईटः पक्षे साधितं। ततः राल्लोपः इति एतेन सूत्रेण रेफात् परयोश्चोर्लोपः स्यात् कौ झलादौ अनुनासिके च प्रत्यये इति वलोपे सति लघुपदगुणे च सति तत्र तोतोर्ति इति रूपं सिद्ध्यति। परन्तु तत्र नाम गुणनिषेधस्तु न भवति। नाम पुगन्तलघुपदस्य इत्यनेन प्राप्यमाणः गुणनिषेधस्तु न भवति। तर्हि गुणनिषेधः कः सः गुणनिषेधः यः अत्र प्राप्नोति अथवा यस्य प्राप्तेः शङ्का क्रियते इति चेत् तादृश शङ्काव्याजेन अथवा तादृश सूत्रस्य प्रकृते अप्रवृत्तिव्याजेन वा सूत्रं बोधितवान् न धातुलोप आर्थधातुके यस्य च सूत्रार्थः अस्माभिः दृष्टः। धात्वंशलोपनिमित्ते आर्धधातुके परे इको गुणवृद्धिः न स्तः इति। ततः उक्तम् इति नेहनिषेधः तिवादीनाम् अनार्धधातुकत्वात् इति। अतः पुगन्तलोपगुणः भवत्येव तोतोर्ति इति सिद्ध्यत्येव इति पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्।
धात्वंश लोपनिमित्त इति धातुं लोपयति इति धातुलोपः कर्मण्यण धातुलोपनिमित्ते आर्धधातुके परे इति यावत् लोलुव इत्याद्युदाहरणं लूञ धातोर्यङन्तात् पचाद्यचि यङोचि च इत्यच प्रत्ययमाश्रित्य यङो लुकि अच प्रत्ययमाश्रित्य प्राप्तो गुणोनेन निषिध्यते मरीमृज इति तु वृद्धिनिषेधोदाहरणं धात्विति किं शीं शयिता इह उत्सृष्टानुबन्धस्य धातुत्वं न तु सानुबन्धस्य इति कैयटमते तु धातुग्रहणं स्पष्टार्थम् एतं सूत्रे भाष्ये प्रत्याख्यातं हरदत्तेन पुनरुद्धृतं कौस्तुभेन तु तदपि दूषयित्वा प्रत्याख्यातमेव इति नेहेति तोतोर्ति इत्यत्र अयं गुणनिषेधो नेत्यर्थः इति तत्र अस्माभिः एतावत् पर्यन्तः व्याख्यागतः च भागः गते पाठे पठितः अयम् अस्मत्क्रमे 12 पाठः यङ्लुक् प्रकरणस्य आसीत् अधुना तावत् अस्मत्क्रमे यङ्लुक् प्रकरणस्यास्य 13 पाठः आरब्धो भवति तुर्वी इति धातोः यङ्लुवन्तानि रूपाणि वयं साधयन्तः स्मः तत्र एतावता प्रथमपुरुषस्य एकवचने एव अस्माभिः रूपं साधितं वर्तते अग्रे अन्यानि रूपाणि अत्र द्रष्टव्यानि सन्ति केच विशेषाः अत्र उच्यमानाः सन्ति अन्ये प्रकरणे तेऽपि द्रष्टव्याः वर्तन्ते व्याख्याता इङ्गितं करोति हलिचेति मूले पश्यामः मूलं पश्यामश्चेत् तत्र उक्तं हलिच इति दीर्घः इति ततः उक्तं तोतुर्वुत्तस् इति स्थिते लोपो व्योर्वलिति वकारस्य लोपं बाधित्वा क्षोः षूढनुनासिके इति ऊठि प्राप्ते वकारस्य अनेन लोपे तत्र तोतुर्वत्तस् इति स्थितिः अस्ति खलु लोपो व्योर्वलिति वकारस्य लोपं बाधितं लोपस्य बाधः जायते क्षोः षूडनुनासिके इति ऊठि प्राप्ते नाम ऊठ अत्र प्राप्तः भवति ततः वकारस्य अनेन लोपे अनेन नाम हलिच इत्यनेन इति भावः अनेन लोपे नैव हलिच इत्यनेन वकारस्य लोपस्तु तत्र आम् अनेन नाम इदमस्ति खलु राल्लोपः इति पठितं खलु अतः तत्र तद्द्रष्टव्यं सूत्रस्य कः अर्थः रेफात् परयोः छोः लोपः स्यात् क्वौ झलादौ अनुनासिकादौ च प्रत्यये परे इति खलु अतः प्रकृते व्याख्यात्र अनेन इति यदुक्तं तत्र राल्लोपः इति अवगच्छन्तु यतः तस्यैव अत्र निमित्तानि सन्ति तच्च सूत्रम् अस्माभिः गतपाठे पठितमेव समीचीनम् अस्तु ततः कथयति लोपे हलिच इति दीर्घ इत्यर्थः एवं तर्हि तोतूर्तस् सस्यरूपे विसर्गस्य तोतूर्तः इति रूपं सिद्धं भवति अग्रे कथयति व्याख्याता यद्यपि तोतूर्ति इत्यत्र क्षोः इत्यूठः अप्रवृत्तेर्वकारस्य लोपो व्योर्वलिति लोपः सिद्ध्यति तथापि तोतूर्ति इत्यादौ ऊठो बाधनाय आवश्यकोऽयं लोपः न्याय्यत्वात् तोतूर्ति इत्यत्रापि उपन्यस्तः इति बोध्यम् अस्तु समीचीनं ततः अग्रे बहुवचनं भवति तत्र तोतूर्वति इति क्रियापदं भवति समीचीनं बहुवचने इदं भवति तदेव कथयति व्याख्याता अदभ्यस्तात् इति अत् उपतः याञ्चति दीर्घः तोतूर्वति ततः मध्यमपुरुषस्य एकवचने कथयति व्याख्याता तोतूर्वीषि पक्षे तोतू
तोतोर्षि नाम ईडभावपक्षे, द्विवचने तोतूर्थः, बहुवचने तोतूर्था। सम्यक् उत्तमपुरुषस्यापि रूपाणि कथयति। ईटः पक्षे तोतूर्वीमि, ईडभावपक्षे तोतूर्मि, द्विवचने तोतूर्वः, बहुवचने तोतूर्मः। ततः लिटि अग्रे उक्तवान् तोतूर्वाञ्चकार, रूपाणि वदामः। तोतूर्वाञ्चकार, तोतूर्वाञ्चक्रतुः, तोतूर्वाञ्चक्रुः, तोतूर्वाञ्चकर्थ, तोतूर्वाञ्चक्रतुः, तोतूर्वाञ्चक्र, तोतूर्वाञ्चकार, तोतूर्वाञ्चकर, तोतूर्वाञ्चकृव, तोतूर्वाञ्चकृम। भुविलिटि तोतूर्वां बभूव, तोतूर्वां बभूवतुः, तोतूर्वां बभूवुः, तोतूर्वां बभूविथ, तोतूर्वां बभूवथुः, तोतूर्वां बभूव, तोतूर्वां बभूव, तोतूर्वां बभूविव, तोतूर्वां बभूविम। असिलिटि तोतूर्वामास, तोतूर्वामासतुः, तोतूर्वामासुः, तोतूर्वामासिथ, तोतूर्वामासथुः, तोतूर्वामास, तोतूर्वामास, तोतूर्वामासिव, तोतूर्वामासिम। लुटि तोतूर्विता, तोतूर्वितारौ, तोतूर्वितारः, तोतूर्वितासि, तोतूर्वितास्थः, तोतूर्वितास्थः, तोतूर्वितास्मि, तोतूर्वितास्वः, तोतूर्वितास्मः। लुटि लुटि जातानि लृटि तोतूर्विष्यति, तोतूर्विष्यतः, तोतूर्विष्यन्ति, तोतूर्विष्यसि, तोतूर्विष्यत्थः, तोतूर्विष्यथः, तोतूर्विष्यामि, तोतूर्विष्यावः, तोतूर्विष्यामः। लुटि लृटि व्याख्यात्रापि उक्तानि। इदानीं लोटं प्रविष्टवान् तत्र कथयति तोतूर्वीतु इति ईटः पक्षे तदभावे तोतूर्तु इति कथयति। तातनः पक्षे कथयति तोतूर्तात्, द्विवचने तोतूर्तां, बहुवचने तोतूर्वतु। मध्यमपुरुषस्य एकवचने कथयति तोतूर्हि, एवं खलु। ततः तोतूर्वाणि नाम तोतूर्हि पक्षे तोतूर्तात् इति भवति खलु। ततः तोतूर्तं, तोतूर्त, तोतूर्वाणि इति उत्तमपुरुषस्य रूपं दत्तवान्। तदनन्तरं तत्र पूर्णविराममपि स्थापयन्तु, मम टीकायां नास्ति, अतः स्थापयन्नस्मि। भवतां पुस्तके अस्ति चेत् चिन्ता नास्ति। तोतूर्वाणि, तोतूर्वाव, तोतूर्वाम। इतः अग्रे लङ्लकारस्य रूपाणि कथयति। तत्र ईटः पक्षे कथयति अतोतूर्वीत् इति। ईडभावे कथयति अतोतोः, द्विवचने अतोतूर्तां, बहुवचने अतोतूर्वुः। मध्यमपुरुषे ईटः पक्षे कथयति अतोतूर्वीः, ईडभावे कथयति अतोतोः, द्विवचने अतोतूर्तं, बहुवचने अतोतूर्त। उत्तमपुरुषस्य रूपाणि कथयति अतोतूर्वम्, अतोतूर्व, अतोतूर्म। विधिलिङ्गे कथयति तोतूर्व्यात्, तोतूर्व्यात्, तोतूर्व्यातां, तोतूर्व्युः, तोतूर्व्याः, तोतूर्व्यातं, तोतूर्व्याता, तोतूर्व्यां, तोतूर्व्याव, तोतूर्व्याम। आशीर्लिङ्गे तोतूर्व्यात्, तोतूर्व्यास्तां, तोतूर्व्यासुः, तोतूर्व्याः, तोतूर्व्यास्तं, तोतूर्व्यास्त, तोतूर्व्यासं, तोतूर्व्यास्व, तोतूर्व्यास्म। ततः अग्रे आशीर्लिङ्गे अपि रूपाणि उक्तानि खलु। येन अग्रे तत्र लुङ् लकारः भवति खलु। व्याख्याता कथयति लुङि अस्ति चोपृक्तेति नित्यमीट्। अतोतूर्वीत्, अतोतूर्वीत्, अतोतूर्विष्टाम्, अतोतूर्विषुः, अतोतूर्वीः, अतोतूर्विष्टम्, अतोतूर्विष्ट, अतोतूर्विषम्, अतोतूर्विश्व, अतोतूर्विष्म। लृङि अपि कथयति अतोतूर्विष्यत्, अतोतूर्विष्यत्, अतोतूर्विष्यताम्, अतोतूर्विष्यन्, अतोतूर्विष्यः, अतोतूर्विष्यतम्, अतोतूर्विष्यत, अतोतूर्विष्यम्, अतोतूर्विष्याव, अतोतूर्विष्याम इतीमानि रूपाणि कथयति। ततः अग्रे कथयति थुर्वीधातोरुदाहरति, तोथोर्तीति, नाम तोथोर्ति इति, नाम यथा तोतोर्ति इति साधितम् ईडभावपक्षे तदा अत्र इदं रूपं भवति। कथयति तुर्वीवद्रूपाणि भवन्ति इति भावः। अतः क्रमशः रूपाणि वदामः। तत्र लटि तोथूर्वीति, तोथोर्ति, तोथूर्तः, तोथूर्वति इति प्रथमपुरुषे, तोथूर्वीषि, तोथोर्षि, तोथूर्थः, तोथूर्थ। अयमपि हिंसार्थकः एव खलु।
उत्तमपुरुषे तोथूर्वीमि तोथोर्मि तोथूर्वः तोथूर्मः लिटि तोथूर्वाञ्चकार तोथूर्वाञ्चक्रतुः तोथूर्वाञ्चक्रुः तोथूर्वाञ्चकर्थ तोथूर्वाञ्चक्रतुः तोथूर्वाञ्चक्र तोथूर्वाञ्चकार तोथूर्वाञ्चकर तोथूर्वाञ्चकृव तोथूर्वाञ्चकृव भुवि लिटि तोथूर्वां बभूव तोथूर्वां बभूवतुः तोथूर्वां बभूवुः तोथूर्वां बभूविथ तोथूर्वां बभूवथुः तोथूर्वां बभूव तोथूर्वां बभूव तोथूर्वां बभूविव तोथूर्वां बभूविम असिलिटि तोथूर्वामासा तोथूर्वामासतुः तोथूर्वामासा तोथूर्वामासिथ तोथूर्वामासथुः तोथूर्वामासा तोथूर्वामासा तोथूर्वामासिव तोथूर्वामासिम लुटि तोथूर्विता तोथूर्वितारौ तोथूर्वितारः तोथूर्वितासि तोथूर्वितास्थः तोथूर्वितास्थः तोथूर्वितास्मि तोथूर्वितास्वः तोथूर्वितास्मः लृटि तोथूर्विष्यति तोथूर्विष्यताः तोथूर्विष्यन्ति तोथूर्विष्यसि तोथूर्विष्यत्थः तोथूर्विष्यथः तोथूर्विष्यामि तोथूर्विष्यावः तोथूर्विष्यामः लोटि तोथूर्वीतु तोथूर्तु तोथूर्तात् रूपत्रयं प्रथमपुरुषस्य एकवचने द्विवचने तोथूर्तां बहुवचने तोथूर्वतु मध्यमपुरुषे तोथूर्हि तोथूर्तात् तोथूर्तं तोथूर्त उत्तमपुरुषे तोथूर्ताणि तोथूर्ताव तोथूर्वाव तोथूर्वाम लङि अतोथूर्वीत् अतोथोः अतोथूर्ताम् अतोथूर्वुः अतोथूर्वीः अतोर्थोः अतोथूर्तम् अतोथूर्त अतोथूर्वम् अतोथूर्व अतोथूर्म विधिलिङि तोथूर्व्या तोथूर्व्यास्तां तोथूर्व्युः तोथूर्व्याः तोथूर्व्यास्तं तोथूर्व्यास्त तोथूर्व्यासं तोथूर्या तोथूर्व्यातां तोथूर्व्युः तोथूर्याः तोथूर्यातं तोथूर्यात तोथूर्यां तोथूर्याव तोथूर्याम आशीलिङि तोथूर्यात् तोथूर्व्यास्तां तोथूर्व्यासुः तोथूर्व्याः तोथूर्व्यास्तं तोथूर्व्यास्त तोथूर्व्यासं तोथूर्व्यास्व तोथूर्व्यास्म समीचीनं ततः लुङि अतोथूर्वीत् अतोथूर्विष्टाम् अतोथूर्विषुः अतोथूर्वीः अतोथूर्विष्टम् अतोथूर्विष्ट अतोथूर्विषम् अतोथूर्विश्व अतोथूर्विष्म लृङि अतोथूर्विष्यत् अतोथूर्विष्यताम् अतोथूर्विष्यन् अतोथूर्विष्यः अतोथूर्विष्यतम् अतोथूर्विष्यत अतोथूर्विष्यम् अतोथूर्विष्याव अतोथूर्विष्याम इमानि रूपाणि भवन्ति अग्रे दोदोर्ति इत्यस्ति कथयति व्याख्याता दुर्विधातोरूपं नाम लटि प्रथमपुरुषस्य ईडभावपक्षे इदं रूपं भवति वयं तु क्रमशः अत्र रूपाणि कथयामः अयमपि हिंसार्थकेषु एव अन्यतमः धातुः पूर्वम् अस्माभिः पठितः वर्तते अस्य लटि दोदूर्वीति दोदोर्ति इति तु मूले दत्तमेव अस्ति ततः द्विवचने दोदूर्तः दूर्वति इति बहुवचने मध्यमपुरुषे दोदूर्वीषि दोदोर्षि दोदूर्थः दोदूर्थ दोदूर्वीमि दोदोर्मि दोदूर्वः दोदूर्मः लिटि क्री लिटि दोदूर्वाञ्चकार दोदूर्वाञ्चक्रतुः दोदूर्वाञ्चक्रुः चकर्थ दोदूर्वाञ्चक्रतुः दोदूर्वाञ्चक्र दोदूर्वाञ्चकार दोदूर्वाञ्चक्र दोदूर्वाञ्चकृव दोदूर्वाञ्चकृव भुविलिटि दोदूर्वां बभूव दोदूर्वां बभूवतुः दोदूर्वां बभूवुः दोदूर्वां बभूविथ दोदूर्वां बभूवथुः दोदूर्वां बभूव दोदूर्वां बभूव दोदूर्वां बभूविव दोदूर्वां बभूविम सिलिटि दोदूर्वामासा दोदूर्वामासतुः दोदूर्वामासुः दोदूर्वामासिथ दोदूर्वामासथुः दोदूर्वामासा दोदूर्वामासा दोदूर्वामासिव दोदूर्वामासिम लुटि दोदूर्विता दोदूर्वितारौ दोदूर्वितारः दोदूर्वितासि दोदूर्वितास्थः दोदूर्वितास्था दोदूर्वितास्मि दोदूर्वितास्वः दोदूर्वितास्मः लृटि दोदूर्विष्यति दोदूर्विष्यतः दोदूर्विष्यन्ति दोदूर्विष्यसि दोदूर्विष्यत्थः दोदूर्विष्यथ दोदूर्विष्यामि दोदूर्विष्यावः दोदूर्विष्यामः लोटि दोदूर्वीतु दोदोर्तु दोदूर्तात् दोदूर्तां दोदूर्वतु इति प्रथमपुरुषः दोदूर्हि दोदूर्तात् दोदूर्तं दोदूर्त इति मध्यमपुरुषः दोदूर्वाणि दोदूर्वाव दोदूर्वाम इति उत्तमपुरुषः लङि अदोदूर्वीत् अदोदोर्तोः अदोर्दोः अदोदूर्ताम् अदोदूर्वुः इति प्रथमपुरुषः अदोदूर्वीः अदोदोर्दोः अदोर्दोः ईडभावपक्षे द्विवचने अदोदूर्तम् अदोदूर्त इति मध्यमपुरुषे
अदोदूर्वम् अदोदूर्व अदोदूर्म इति च उत्तमपुरुषे रूपाणि भवन्ति विधिलिङ्गि दोदूर्व्या दोदूर्व्यातां दोदूर्व्युः दोदूर्व्याः दोदूर्व्यातं दोदूर्व्यात दोदूर्व्यां दोदूर्व्याव दोदूर्व्याम आशीलिङ्गि दोदूर्व्यात् दोदूर्व्यास्तां दोदूर्व्यासुः दोदूर्व्याः दोदूर्व्यास्तं दोदूर्व्यास्ता दोदूर्व्यासं दोदूर्व्यास्व दोदूर्व्यास्म विधिलिङ्गि अदोदूर्वीत् नैव अग्रे तु लुङ्लकारः भवति खलु आम् अदोदूर्वीत् अदोदूर्विष्टाम् अदोदूर्विषुः अदोदूर्वीः अदोदूर्विष्टम् अदोदूर्विष्ट अदोदूर्विषम् अदोदूर्विश्व अदोदूर्विष्म लृङ्लकारे अदोदूर्विष्यत् अदोदूर्विष्यत्ताम् अदोदूर्विष्यन् अदोदूर्विष्यः अदोदूर्विष्यतम् अदोदूर्विष्यत अदोदूर्विष्यम् अदोदूर्विष्याव अदोदूर्विष्याम अग्रे कथयति व्याख्या दोधोर्ति कथयति धुर्विधातो रूपम् इति दोधोर्ति इति दत्तं खलु ईडभावपक्षे क्रमशः वदामः रूपाणि तत्र लटि दोधूर्वीति दोधोर्ति दोधूर्तः दोधूर्वति इति प्रथमपुरुषः दोधूर्वीषि दोधोर्षि दोधूर्षः दोधूर्थः दोधूर्थ इति मध्यमपुरुषः दोधूर्वीमि दोधूर्मि दोधूर्वः दोधूर्म इति उत्तमपुरुषः लिटि तत्र विक्रीं लिटि दोधूर्वाञ्चकार दोधूर्वाञ्चक्रतुः दोधूर्वाञ्चक्रुः दोधूर्वाञ्चकर्थ दोधूर्वाञ्चक्रतुः दोधूर्वाञ्चक्र दोधूर्वाञ्चकार दोधूर्वाञ्चक्र दोधूर्वाञ्चकृव दोधूर्वाञ्चकृम भूलिटि दोधूर्वां बभूव दोधूर्वां बभूवतुः दोधूर्वां बभूवुः दोधूर्वां बभूविथ दोधूर्वां बभूवथुः दोधूर्वां बभूव दोधूर्वां बभूव दोधूर्वां बभूविव दोधूर्वां बभूविम असिलिटि दोधूर्वामास दोधूर्वामासतुः दोधूर्वामासुः दोधूर्वामासिथ दोधूर्वामासथुः दोधूर्वामास दोधूर्वामास दोधूर्वामासिव दोधूर्वामासिमलुटि दोधूर्विता दोधूर्वितारौ दोधूर्वितारः दोधूर्वितासि दोधूर्वितास्थः दोधूर्वितास्था दोधूर्वितास्मि दोधूर्वितास्वः दोधूर्वितास्मः लृटि दोधूर्विष्यति दोधूर्विष्यतः दोधूर्विष्यन्ति दोधूर्विष्यसि दोधूर्विष्यत्थः दोधूर्विष्यथ दोधूर्विष्यामि दोधूर्विष्यावः दोधूर्विष्यामः ततः लोटि दोधूर्वीतु दोधोर्तु दोधूर्ता दोधूर्तां दोधूर्वतु इति प्रथमपुरुषः दोधूर्हि दोधूर्ता दोधूर्तं दोधूर्ता इति मध्यमपुरुषः दोधूर्वाणि दोधूर्वाव दोधूर्वाम इति उत्तमपुरुषः ततः लङि लङि अदोधूर्वीति ईटः पक्षे ईडभावपक्षे अदोर्धोः तथा अदोधूर्ताम् अदोधूर्वुः इति प्रथमपुरुषस्य रूपाणि भवन्ति मध्यमपुरुषे अदोधूर्वीः अदोर्धोः अदोधूर्तम् अदोधूर्ता अदोधूर्वम् इति उत्तम अदोधूर्त इति मध्यमपुरुषे अदोधूर्वम् अदोधूर्व अदोधूर्म इति उत्तमपुरुषे च रूपाणि भवन्ति विधिलिङ्गि दोधूर्व्या दोधूर्व्यातां दोधूर्व्युः दोधूर्व्याः दोधूर्व्यातं दोधूर्व्यात दोधूर्व्यं दोधूर्व्यां दोधूर्व्याव दोधूर्व्याम आशीलिङ्गि दोधूर्व्या दोधूर्व्यास्तां दोधूर्व्यासुः दोधूर्व्याः दोधूर्व्यास्तं दोधूर्व्यास्त दोधूर्व्यासं दोधूर्व्यास्व दोधूर्व्यास्म लुङि अदोधूर्वीत् अदोधूर्विष्टाम् अदोधूर्विषुः अदोधूर्वीः अदोधूर्विष्टम् अदोधूर्विष्ट अदोधूर्विषम् अदोधूर्विश्व अदोधूर्विष्म लृङि अदोधूर्विष्यत् अदोधूर्विष्यताम् अदोधूर्विष्यन् अदोधूर्विष्यः अदोधूर्विष्यतम् अदोधूर्विष्यत अदोधूर्विष्यम् अदोधूर्विष्याव अदोधूर्विष्याम इमानि रूपाणि भवन्ति ततः अग्रे कथयति व्याख्याता मूर्च्छाधातोः मूर्च्छा मोहसमुच्छ्राययोः इति पूर्वं पठितः खलु धातुः भादौ मूर्च्छाधातोः मोमूर्च्छीति इति सिद्धवत्कृत्य ईडभावे आह मोमूर्तीति कथयति राल्लोपः इति छस्य लोपः इति भावः खलु अग्रे कथयति मोमूर्ति इत्यादि इति मूले पश्यन्तु मोमूर्ति मोमूर्तः मोमूर्च्छति इत्यादि सम्यक् तर्हि
अत्र प्रथमपुरुषे मोमोर्च्छीति इति ईट् पक्षे तदभावे मोमोर्ति इति मूले रूपं दत्तमेव अस्ति। द्विवचने मोमूर्तः, बहुवचने मोमूर्च्छति इति मूले रूपं दत्तम् एव अस्ति। सम्यक्। अतः मध्यमपुरुषस्य रूपद्वयं कथयति व्याख्याता मोमूर्च्छीमि मोमोर्षि। नैव एतत् उत्तमपुरुषं सत्यं सत्यं मध्यमपुरुषस्य मया एव सम्यक् न पठितं, पुनः पठामि। मोमूर्च्छीषि मोमोर्षि इति तत्र मध्यमपुरुषस्य एकवचने। द्विवचने मोमूर्थः, बहुवचने मोमूर्थ इमानि अपि ज्ञेयानि। उत्तमपुरुषस्य एकवचने कथयति व्याख्याता मोमूर्च्छीमि मोमूर्मि। द्विवचने कथयति मोमूर्च्छ्वः, बहुवचने मोमूर्मः इत्यपि ज्ञेयम्। ततः साक्षात् लोटि प्रविष्टः, परन्तु वयं ततः प्राक्तनानि अपि रूपाणि वदामः। तत्र लिटि, क्रीन् लिटि, मोमूर्च्छाञ्चकार, मोमूर्च्छाञ्चक्रतुः, मोमूर्च्छाञ्चक्रुः, मोमूर्च्छाञ्चकर्थ, मोमूर्च्छाञ्चक्रतुः, मोमूर्च्छाञ्चक्र, मोमूर्च्छाञ्चकार, मोमूर्च्छाञ्चक्र, मोमूर्च्छाञ्चकृप, मोमूर्च्छाञ्चकृप, भुविलिटि। मोमूर्च्छां बभूव, मोमूर्च्छां बभूवतुः, मोमूर्च्छां बभूवुः, मोमूर्च्छां बभूविथ, मोमूर्च्छां बभूवथुः, मोमूर्च्छां बभूव, मोमूर्च्छां बभूव, मोमूर्च्छां बभूविव, मोमूर्च्छां बभूविम, असिलिटि। मोमूर्च्छामास, मोमूर्च्छामासतुः, मोमूर्च्छामासुः, मोमूर्च्छामासिथ, मोमूर्च्छामासथुः, मोमूर्च्छामास, मोमूर्च्छामास, मोमूर्च्छामासिव, मोमूर्च्छामासिम, लुटि। मोमूर्च्छिता, मोमूर्च्छितारो, मोमूर्च्छितारः, मोमूर्च्छितासि, मोमूर्च्छितास्थः, मोमूर्च्छितास्थ, मोमूर्च्छितास्मि, मोमूर्च्छितास्वः, मोमूर्च्छितास्मः, लृटि। मोमूर्च्छिष्यति, मोमूर्च्छिष्यतः, मोमूर्च्छिष्यन्ति, मोमूर्च्छिष्यसि, मोमूर्च्छिष्यथः, मोमूर्च्छिष्यथः, मोमूर्च्छिष्यामि, मोमूर्च्छिष्यावः, मोमूर्च्छिष्यामः, लोटि। मोमूर्च्छितु इति ईटः पक्षे, ईडभावपक्षे मोमूर्तु। द्विवचने तादङ्गपक्षे मोमूर्तात्, द्विवचने मोमूर्तां, बहुवचने मोमूर्च्छतु। मध्यमपुरुषस्य एकवचनस्य रूपं कथयति व्याख्याता मोमूर्हि। एवं खलु। सेर्ह्यपिच्चा इति खलु। हिः अपित् इति भवति। अतः अपि सार्वधातुकम् इतिवत् भवति, अतः गुणः न स्यात् खलु। मोमूर्हि इत्येव तत्र भवेत्, एवं खलु। ततः अत्र तातङः पक्षे मोमूर्तात्, द्विवचने मोमूर्तं, बहुवचने मोमूर्त। उत्तमपुरुषे मोमूर्च्छानि णत्वं न भविष्यति चकारव्यवधानात्। मोमूर्च्छाव, मोमूर्च्छाम, सम्यक्। लङि कथयति व्याख्याता अमोमूर्च्छीत्। ईडभावपक्षे अपि कथयति अमोमूः। द्विवचने अमोमूर्तां, बहुवचने अमोमूर्च्छुः। तत्र मध्यमपुरुषस्य एकवचने ईटः पक्षे अमोमूर्च्छीः व्याख्याता कथयति सिप्यप्येवमेव, नाम अमोमूः इति पूर्वदेव रूपमिति भावः। सम्यक्। द्विवचने अमोमूर्तं, बहुवचने अमोमूर्त, उत्तमपुरुषे अमोमूर्च्छम्, अमोमूर्च्छ्व, अमोमूर्च्छ्म, अमोमूर्म, अनैव अमोमूर्च्छ्व, अमोमूर्च्छ्म। अग्रे विधिनिङि मोमूर्च्छात्, मोमूर्च्छातां, मोमूर्च्छुः, मोमूर्च्छाः, मोमूर्च्छातं, मोमूर्च्छाता, मोमूर्च्छां, मोमूर्च्छाव, मोमूर्च्छाम, आशीर्लिङि मोमूर्च्छात्, मोमूर्च्छास्तां, मोमूर्च्छासुः, मोमूर्च्छाः, मोमूर्च्छास्तं, मोमूर्च्छास्त, मोमूर्च्छासं, मोमूर्च्छास्व, मोमूर्च्छास्म, लुङि अमोमूर्च्छीत्, अमोमूर्च्छिष्टाम्, अमोमूर्च्छिषुः, अमोमूर्च्छीः, अमोमूर्च्छिष्टम्, अमोमूर्च्छिष्ट। व्याख्याता कथयति लुङि अस्ति जो वृत्ते इति नित्यमीट् अमोमूर्च्छीत्। पुनः वदामि अमोमूर्च्छीत्, अमोमूर्च्छिष्टाम्, अमोमूर्च्छिषुः, अमोमूर्च्छीः, अमोमूर्च्छिष्टम्, अमोमूर्च्छिष्ट, अमोमूर्च्छिषम्, अमोमूर्च्छिष्व, अमोमूर्च्छिष्म, लृङि अमोमूर्च्छिष्यत् इति उक्तवान्। रूपाणि कथयामः अमोमूर्च्छिष्यत्, अमोमूर्च्छिष्यताम्, अमोमूर्च्छिष्यन्, अमोमूर्च्छिष्यः, अमोमूर्च्छिष्यतम्, अमोमूर्च्छिष्यत, अमोमूर्च्छिष्यन्, अमोमूर्च्छिष्याव, अमोमूर्च्छिष्याम। समीचीनम्। इदानीम् अग्रे कथयति
अग्रे यः विशेषः उच्यमानः अस्ति सः विशेषः अजगतिक्षेपणयोः इति धातुसम्बद्धः उच्यमानः वर्तते। तत्र अस्माभिः अजेर्व्यघञपोः इति सूत्रस्थः विशेषः अपि अत्र स्मर्तव्यः। तत्र तस्य सूत्रस्य अर्थः अपि अत्र अस्माभिः स्मर्तव्यः। तत्र उक्तं सूत्रार्थः दृष्टः आसीत् अजेर्वी इत्ययमादेशस्य आर्धधातुके विषये घञमपञ्च वर्जयित्वा एवं खलु। तम् अर्थं बुद्धौ पुरस्कृत्य तत्र तं विचारं बुद्धौ संस्मृत्य इदानीम् अग्रे अत्र कः विचारः उच्यमानः अस्ति इति पश्यामः। कथयति विषयसप्तमी इति कथयति मूले उक्तं खलु आर्धधातुः इति विषयसप्तमी क्व कथयति अजेर्व्यघञपोः इति वीभावविधौ आर्धधातुके इत्यनुवृत्तं विषयसप्तम्यन्तमाश्रीयते अत एव तत्र आर्धधातुकविषये इत्युक्तं खलु। कथयति न तु परसप्तमीत्यर्थः ततः किमित्यत आह तेनेति तेन यङि विवक्षिते अजेर्वी भावः भवति इति भावः यङि विवक्षिते सति सम्यक् कथयति विषयसप्तम्याश्रयणेन इत्यर्थः। कथयति विवक्षिते इति नाम यङि विवक्षिते ततः प्रागेव अजेर्वी भावः इत्यर्थः एवं खलु। अन्यथा तत्र अजधातोः यङ् तु न भवत्येव खलु। आर्धधातुकपरकत्वं यदि तत्र परसप्तमी इति उच्येत तर्हि आर्धधातुकपरकत्वाभावे सः च कः सः यङ् आर्धधातुकपरकत्वाभावे तस्य यङ् लुकि नाम यङः परकत्वाभावे यङ् लुकि तस्य रूपाणि न स्युः खलु। परन्तु तत्र उच्यते विवक्ष्यते यदि तर्हि विवक्षिते सत्येव ततः प्रायो न तस्य विधानात् पूर्वमेव अत्र वीभावः भवति। वीभावः यदि जातः तर्हि तु यङ् सम्भवति तदेव कथयति अग्रे एवञ्च कृते वीभावे हलादित्वात् यङ् लभ्यते मत्वा आह वेवीयते नाम हलादित्वं तदा सम्भवति अतः हलादित्वं सम्भवति इति कृत्वा यङ् भवति। वेवीयते वेवीयते वेवीयन्ते इत्यादीनि रूपाणि अत्र भवन्ति एवं खलु। यद्यपि यङन्तं वेवीयते इति एवं खलु न तु यङ्लुङन्तं वा न वा। अतः प्रकृते तथापि अत्र यङ्लुक् सम्बद्धा चर्चापि अग्रे वर्तते। अतः तदर्थम् अत्र एषः विचारः पुनः उपस्थापितः यङन्तप्रकरणे न कृतः इति भावः। तर्हि यङि वा भवतु रूपाणि वदामः तत्र लटि वेवीयते वेवीयते वेवीयन्ते वेवीयसे वेवीयते वेवीयध्वे वेवीये वेवीयावहे वेवीयामहे लिटि क्रीलिटि वेवीयाञ्चक्रे वेवीयाञ्चक्राथे वेवीयाञ्चक्रिरे वेवीयाञ्चक्रिषे वेवीयाञ्चक्राथे वेवीयाञ्चक्रिड्वे वेवीयाञ्चक्रे वेवीयाञ्चक्रिवहे वेवीयाञ्चक्रिमहे भुविलिटि वेवीयामास वेवीयामास वेवीयामासतुः वेवीयामासुः वेवीयामासिथ वेवीयामासतुः वेवीयामास वेवीयामास वेवीयामासिव वेवीयामासीम एवं खलु। असिलिटि नैव भुविलिटि आदौ वक्तव्यानि खलु मया वेवीयां बभूव वेवीयां बभूवतुः वेवीयां बभूवुः वेवीयां बभूविथ वेवीयां बभूवतुः वेवीयां बभूव वेवीयां बभूव वेवीयां बभूविव वेवीयां बभूविम। ततः असिलिटि वेवीयामास वेवीयामासतुः वेवीयामासुः वेवीयामासिथ वेवीयामासतुः वेवीयामास वेवीयामास वेवीयामासिव वेवीयामास सर्वत्र वी इति दीर्घः। लुटि वेवीयिता वेवीयितारौ वेवीयितारः वेवीयितासे वेवीयितासाथे वेवीयिताध्वे वेवीयिताहे वेवीयितास्वहे वेवीयितास्महे लृटि वेवीयिष्यते वेवीयिष्येते वेवीयिष्यन्ते वेवीयिष्यसे वेवीयिष्यथे वेवीयिष्यध्वे वेवीयिष्ये वेवीयिष्यावहे वेवीयिष्यामहे लोटि वेवीयतां वेवीयेतां वेवीयन्तां वेवीयस्व वेवीयेथां वेवीयध्वं वेवीयै वेवीयावहै वेवीयामहै लङि
अवेवीयत अवेवीयेताम् अवेवीयन्त अवेवीयथाः अवेवीयेथाम् अवेवीयध्वम् अवेवीये अवेवीयावहि अवेवीयामहि विधिलिङ्गि वेवीयेत वेवीयेयातां वेवीयेरन् वेवीयेथाः वेवीयेयाथां वेवीयेध्वं वेवीयेय वेवीयेवहि वेवीयेमहि आश्रीलिङ्गि वेवीशिष्ट वेवीषीयास्तां वेवीषीरन् वेवीशिष्ठाः वेवीषीयास्तां वेवीषीध्वं वेवीषीय वेवीषीवहि वेवीषीमहि लृङि अवेवीयिष्ट अवेवीषाताम् अवेवीषत अवेवीष्ठाः अवेवीषाताम् अवेवीष्ध्वम् अवेवीषि अवेवीष्वहि अवेवीष्महि लृङि अवेवीष्यत अवेवीष्यत इषयताम् अवेवीष्यन्त अवेवीष्यथाः अवेवीष्यथाम् अवेवीष्यध्वम् अवेवीष्य अवेवीष्यावहे वहि अवेवीष्यामहि इमानि रूपाणि भवन्ति। अग्रे किं कथयति व्याख्याता ननु अजेर्विभावानन्तरं यङि सति तस्य यङो चेति पाक्षिको लुक्कुतो न उदाह्रियते इत्यतः आह नाम यङ्लुवन्तमपि खलु स्यात् तस्य यतोहि यङो चेति पाक्षिकः लुक् प्रवर्तते खलु यङ्लुवन्तानि अपि रूपाणि सम्भवन्ति खलु यथा एतावता साधितान्येव अतः कथयति अस्य यङ् लुक् नास्ति इति अस्य यङ् लुक् नास्ति कथयति लुकापहारे विषयत्व असम्भवेन विभावस्य अप्रवृत्तेः इति लुका अपहारे सति विषयत्व असम्भवेन विषयत्वं तत्र न गम्यते लुक् तु तदैव भविष्यति खलु यदा यङा तत्र उपस्थास्यते परन्तु यङ् तु तत्र नायाति यङ् तु तत्र विवक्ष्यते यङ् विवक्ष्यैव तस्य लुकः अपि विवक्षा कर्तुं न शक्यते लुकः तु तदैव लुक् तु तदैव भवितुमर्हति यदि सः पूर्वम् अस्ति अन्यथा न एवं खलु विभावस्य अतः प्रवृत्तिः न भवति यङ् लुकि सति इति भावः तदेव कथयति लुकालुप्तयङः भाविज्ञानविषयत्वाभावेन इत्यर्थः सम्यक् इति वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमाख्यायां यङ्लुवन्तप्रक्रिया समाप्ता मूले च कथयति इति तिङन्ते यङ्लुक् प्रकरणं महदिदं प्रकरणं सर्वेषु प्रकरणेषु क्लिष्टतमा प्रक्रिया तिङन्तस्य या भवति सा अत्रैव भवति अत्र यदि प्रक्रिया अवगता तर्हि सः प्रक्रियाम् अवगच्छति इति वक्तव्यम् अत्र यदि प्रक्रिया अवगता इति तु अस्ति एव परन्तु यदि अत्रत्या प्रक्रिया उपस्थिता अपि भवति बुद्धौ तर्हि सर्वम् उपस्थितम् अस्ति बुद्धौ इत्येव चिन्तयन्तु यद्यपि मयापि बहुत्र दोषाः आचरिताः स्युः अहं जानामि तथापि भवन्तः सुधीः श्रोतारः अत्र ग्राह्यम् एव गृहीष्यन्ति मम दोषान् तु भवन्तः नूनमेव त्यक्ष्यन्ति मां च क्षाम्यिष्यन्ति इति कृत्वा अद्यतनपाठः अत्रैव उपसंह्रियते मङ्गलं कुर्मः तत्र अयं 13 पाठः अस्य प्रकरणस्य अन्तिमश्च पाठः अयं प्रवृत्तः प्रकरणं च इदं सम्पन्नतां गतं श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च अग्रिमं प्रकरणमादाय पुनः उपस्थिताः भवामः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।